ನಮಸ್ಕಾರ, ಶುಭೋದಯ ನನ್ನೆಲ್ಲ ಆಧ್ಯಾತ್ಮ ಬಂಧುಗಳಿಗೆ ಶುಭ ಬುಧವಾರ. ಸ್ನೇಹಿತರೆ, ನಿನ್ನೆ ಯುಗಾದಿ ಹಬ್ಬ ಆಚರಣೆಯನ್ನು ಮಾಡಿದ್ದೀರಿ. ಇವತ್ತು ವಿಶೇಷವಾಗಿ ಒಂದು ಋಣಬಾಧೆಯನ್ನು ನಾಶ ಮಾಡುವಂಥ ಒಂದು ಶ್ಲೋಕವನ್ನು ನಿಮಗೋಸ್ಕರ ಪಾರಾಯಣ ಮಾಡ್ತಾಯಿದ್ದೀನಿ. ತುಂಬ ಜನ ಕೇಳ್ತಿದ್ರಿ, ಸಾಲಬಾಧೆಗೆ ಋಣಬಾಧೆಗೆ ಶ್ಲೋಕವನ್ನು ತಿಳಿಸ್ಕೊಡಿ ಮೇಡಮ್ ಅಂಥೇಳಿ. ಇದು ಯಮುನಾದೇವಿಯ ಒಂದು ಧ್ಯಾನ ಶ್ಲೋಕ. ಈ ಶ್ಲೋಕವನ್ನು ನಿತ್ಯವಾಗಿ ನೀವು 108 ಬಾರಿ ಕೇಳೋದ್ರಿಂದ ಅಥವಾ ನೀವು ಪಾರಾಯಣ ಮಾಡೋದ್ರಿಂದ ಆದಷ್ಟು ಬೇಗ ನಿಮ್ಮ ಋಣ ಬಾಧೆಗಳು ನಾಶವಾಗುತ್ತೆ ಅನ್ನುವಂಥದ್ದು ಈ ಒಂದು ಶ್ಲೋಕದ ಐತಿಹ್ಯ. ಭಕ್ತಿಯಿಂದ ಈ ಶ್ಲೋಕವನ್ನು ಕೇಳಿಸ್ಕೊಳ್ಳಿ. ವಿಶೇಷವಾಗಿ ಈ ಶ್ಲೋಕವನ್ನು ನೀವು ಕೇಳುವಾಗ ಬೆಳಗ್ಗೆ ಪೂಜೆ ಸಮಯದಲ್ಲಿ ಏನಾದರೂ ನೀವು ಕೇಳ್ತೀರಾ ಅಂತ ಹೇಳಿದ್ರೆ, ನಿಮ್ಮ ಮನೆಯ ದೇವರಿಗೆ ವಿಶೇಷವಾಗಿ ಕೋಸಂಬರಿ ನೈವೇದ್ಯವನ್ನು ಮಾಡಿ ಈ ಒಂದು ಶ್ಲೋಕವನ್ನು ಕೇಳುವಂಥದ್ದು ಅಥವಾ ಹೇಳುವಂಥದ್ದನ್ನು ಮಾಡೋದ್ರಿಂದ ಶೀಘ್ರವಾಗಿ ನಿಮಗೆ ಋಣ ಬಾಧೆಗಳು ನಾಶವಾಗುತ್ತೆ ಅನ್ನುವಂಥದ್ದು. ಅದು ಯಾವುದೇ ರೀತಿಯಲ್ಲೇ ಆಗಿರಬಹುದು, ಹಣಕಾಸಿಂದೇ ಆಗಿರಬಹುದು ಅಥವಾ ಇನ್ಯಾವುದೇ ರೀತಿಯ ಋಣಗಳಿದ್ದರೂ ಕೂಡ ನಿಮಗೆ ನಾಶವಾಗುತ್ತೆ. ಮನುಷ್ಯನಿಗೆ ಋಣ ಜಾಸ್ತಿ ಆದಷ್ಟು ಕಷ್ಟಗಳು ಕೂಡ ಜಾಸ್ತಿ ಆಗುತ್ತೆ. ಹಾಗಾಗಿ ಹೇಳೋದು, ಯಾರಿಂದನೂ ಏನನ್ನು ಕೂಡ ನಾವು ಉಚಿತವಾಗಿ ತಗೊಳ್ಬಾರ್ದು, ಅದು ನಮಗೆ ಋಣ ಬಾಧೆಯನ್ನು ತಂದೊಡ್ಡತ್ತೆ ಅಂತ ಹೇಳಿ. ಬನ್ನಿ, ಶ್ಲೋಕವನ್ನು ಪಾರಾಯಣ ಮಾಡೋಕ್ಕೆ ಶುರು ಮಾಡೋಣ. क्षीरोदार्णवसम्भूते इन्द्रनीलसमप्रभे ध्यानं करोमि यमुने विष्णुरूपी नमोऽस्तु ते. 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 क्षीरोदार्णवसम्भूते इन्द्रनीलसमप्रभे ध्यानं करोमि यमुने विष्णुरूपी नमोऽस्तु ते। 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 क्षीरोदार्णवसम्भूते। इन्द्रनीलसमप्रभे ध्यानं करोमि यमुने विष्णुरूपी नमोऽस्तु ते। क्षीरोदार्णवसम्भूते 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 इन्द्रनीलसमप्रभे ध्यानं करोमि यमुने। विष्णुरूपी नमोऽस्तु ते। क्षीरोदार्णवसम्भूते इन्द्रनीलसमप्रभे ध्यानं करोमि यमुने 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 विष्णुरूपी नमोऽस्तु ते।